सर्वमङ्गलमाङ्गल्ये त्र्यम्बिके गौरी नारायणी नमस्सुते। सृष्टिस्थिति विनाशानां शक्तिभूते सनातने गुणाश्रये गुणमये नारायणी नमस्सुते। चित्रा पौर्णमि पुण्यकाल आरम्भकाल गोमाता पूजानं समर्पयामि। ॐ स्वाधीनवल्लभायै नमः। ॐ महाशक्तये नमः। ॐ भक्तसौभाग्यदारिण्यै नमः। ॐ श्रीगर्यै नमः। ॐ पुरुषार्थप्रदायै नमः। ॐ विघ्ननाशिन्यै नमः। ॐ सर्वव्याधिप्रशमन्यै नमः। ॐ दयामुत्तयै नमः। ॐ साम्राज्यदाहिन्यै नमः। ॐ सर्वलोकवशङ्कर्यै नमः। ॐ सामरस्यपरागिनायै नमः। ॐ प्राणदात्रे नमः। ॐ धनधान्यनिवर्तिन्यै नमः। ॐ नादरूपण्यै नमः। ॐ शुद्धमानसायै नमः। ॐ शिवशक्तिरूपण्यै नमः। ॐ ललितादेविकम्बिकादिने नमः। ॐ वामादि नमः। ॐ ज्येष्ठादि नमः। ॐ रौद्री नमः। ॐ कायिनी नमः। ॐ गलविकरुण्यै नमः। ॐ बलविकरुण्यै नमः। ॐ बलप्रबदन्यै नमः। ॐ इच्छाशक्त्यै नमः। ॐ ज्ञानशक्त्यै नमः। ॐ क्रियाशक्त्यै नमः। ॐ शीतला श्री सर्वमङ्गलादिने नमो नमः। मङ्गलगोमाता पूजानं समर्पयामि। धनलक्ष्मी नमः, धान्यलक्ष्मी नमः, विजयलक्ष्मी नमः, विद्यालक्ष्मी नमः, वीरलक्ष्मी नमः, अन्नलक्ष्मी नमः, स्वर्णलक्ष्मी नमः, सन्तानलक्ष्मी नमः, सौभाग्यलक्ष्मी नमः, महालक्ष्मीन्यै नमो नमः। नानाविधपरिमलपत्र मन्त्रपुष्पाञ्जलिः समर्पयामि। योऽपां पुष्पं वेद पुष्पवान् प्रजावान् वृषभान् भवति। चन्द्रमापानवन् पुष्पं पुष्पवान् प्रजावान् वृषभान् भवति। एवं वेद योपामायुधनं वेद आयुधनभान् भवति। इति धूपमात्रयामि, धूपं दर्शयामि। मनोहरम् आग्नेयं सर्वधूपोऽयं धूपोऽयं प्रियसुता नमो नमः। धूपमात्रयामि, धूपं दर्शयामि। सर्वसाक्षी सर्वसुपुत्री सर्वमेवाप्नोति सर्वं जयसि।